चतुर्थम संभाषण गृहिण्यो संभाषण हरि ओम गीते अस्ति किम गृह ओ शीले किम भो दर्शनमेव दुर्लभम कुत्र गतवती कुत्रापि न गता अहम गृह एव आसम पंचदश दिनेभ्यः बहूनि कार्याणि भवती अहम् मम परिवारः मम पुत्री च तिरुपतिं गतवन्तः तत्र अस्माकं गृहस्य पूजा आसीत् तत्र तु जनानां सम्मर्दः एव आसीत् तत् सर्वं समाप्य ह्यः एव आगताः मम गृहे पुरातनानि कानिचित् भगनानि नष्टानि च वस्तूनि आसन् तानि विक्रीय अन्यानि नूतनानि वस्तूनि आनीतवन्तः स्मः तदेव कार्यम् तद्दिने आपणगमनसमये मार्गे भवत्याः पुत्रः मिलितवान् आसीत् सः उक्तवान् यत् मम जनन्याः गृहे बहूनि कार्याणि इति स्वीकरोतु प्रसादम् सुशीला अपि नास्ति नगरे इति मन्ये सा तु नगरे एव अस्ति यः मम गृहम् आगता आसीत् एवम् आगच्छतु सा सम्यक् तर्जयिष्यामि ताम् अहं आगच्छामि अद्य मम गृहम प्रति मम माता आगच्छति सा षड्दिनानि अत्रैव वासं करिष्यति अतः सप्ताहं यावत् न तिष्ठतु भोः सर्वदा भवत्याः त्वरा किञ्चित् तिष्ठतु नैव भवति अन्यथा मा चिंतयतु आगच्छामी पुनः अस्तु तर्हि पुनर्मिलावः